अवधूतचिन्तनश्री गुरुदेवदत्त्व वक्रकुण्डमहाकाल सूर्यकूर्ते समप्रभा निर्विघ्नम् कुर्मे देव सर्वकारेषु काषायभस्त्रं कर्दण्डारणं कमण्डलं पद्मफरणशङ्खम् चक्रं गदाभूषतं भूषणाढ्यं श्रीपादराजं शरणं तपद्य औदुम्बरकल्पुक्षसङ्गमकां दायकः चिन्तामणि गुरुपादोर्लभं गोलके कृते जनार्जुनदेवस्ते कार्वनन्दनं वापारदाम तु शतकलो श्रीपादवल्लक गुरुब्रह्मा गुरुविष्णु गुरु तस्मै कस्मै नमः ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमितिं द्वन्द्वातीतं गगनशरतिं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं मलमचलं सर्वधिसाक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि अवद्भूतचिन्तनश्रीगुरुदेवदत्त